इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका लता। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य आभासीय पटल माध्यमेन ऐषमः सेमिकॉन सम्मेलनम् उद्घाटितवान्। त्रिदिवसात्मकम् एतत् सम्मेलनम् बेंगलुरू नगरे आयोज्यमानम् अस्ति। प्रधानमन्त्री नरेन्द्रमोदी अद्य सूरत नगरे वैश्विक पाटीदार व्यापार सम्मेलनम् उद्घाटितवान्। प्रधानमन्त्री कथितवान् यत् महामार्याः संकटकाले अपि सूक्ष्म लघु मध्यम उद्यम जगत् प्रशासनस्य सहयोगेन सुष्ठु प्रदर्शनं कुर्वत् अस्ति। केन्द्रीय पथ परिवहन राजमार्ग मन्त्री नितिन गडकरी अद्य तेलंगाना नगरे राष्ट्रिय राजमार्गद्वयं देशाय समर्पितवान्। विदेशमन्त्री डॉ एस जयशंकर निज यात्राया अग्रिमे चरणे बांग्लादेशत भूटानं प्रति प्रस्थित। अपि च भारतीय ऋतु विज्ञान विभागेन महदुष्ण प्रकोप कारणात् राजस्थाने महाराष्ट्रस्य विदर्भस्थले च ऑरेंज वर्णपरा संचेतना प्रसारिता अस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रधानमन्त्री नरेन्द्रमोदी अद्य आभासीय पटलमाध्यमेन ऐषमः सेमिकॉन सम्मेलनम् उद्घाटितवान्। त्रिदिवसात्मकम् एतत् सम्मेलनम् बेंगलुरू नगरे आयोज्यमानम् अस्ति। सम्मेलनावसरे सम्भाषमाणः प्रधानमन्त्री उक्तवान् यत् जगति सेमीकंडक्टर्स इत्येतस्य महत्वपूर्णा भूमिका अस्ति। अस्माकं च उद्देश्यं वैश्विकापूर्ति श्रृंखलायां भारतस्य प्रमुख सहभागिता भवेदिति अस्ति। प्रधानमन्त्री उक्तवान् यत् भारतम् आधुनिक प्रौद्योगिक्याः उच्चगुणवत्तायाः अथ विश्वसनीयतायाः सिद्धान्तम् अभिलक्ष्य एतस्मिन् दिशि कार्यं समीहते। अत्र षट् कारणानि अपि प्रधानमन्त्रिणा प्रतिपादितानि। अवधेयं यत् इलेक्ट्रॉनिक्स विनिर्माणे सेमीकंडक्टर डिजाइन विनिर्माणे नवाचारे च देशः अग्रणी भवेत् इति संकल्पः अस्ति प्रधानमन्त्रिणः। एतस्य संकल्पस्य पूरणार्थमेव एतत् सम्मेलनम् आयोज्यमानम् अस्ति। प्रधानमन्त्री नरेन्द्रमोदी अद्य दृश्य श्रव्य तन्त्र प्रणालिकया गुजरातस्य सूरत नगरे वैश्विक पाटीदार व्यापार सम्मेलनम् उद्घाटितवान्। मिशन विंशति षड्विंशति इत्येतस्य अन्तर्गतं सरदार धामे आयोक्ष्यमाणस्य एतस्य सम्मेलनस्य उद्देश्यं पाटीदार समुदायस्य सामाजिकार्थिक विकासे बलप्रदानम् अस्ति। अत्रावसरे प्रधानमन्त्री उक्तवान् यत् देशे पर्याप्त संसाधनानि उपलब्धानि सन्ति, केवलं आत्मनिर्भर भारतस्य आत्मविश्वासस्य आत्मनिर्भरतापरक भावनायाः प्रबलीकरणस्य आवश्यकता अस्ति। विश्वासः च एषः विकासे समेषां सहभागिता कारणेनैव उत्पत्स्यते। प्रधानमन्त्री कथितवान् यत् महामार्याः संकटकाले अपि सूक्ष्म लघु मध्यम उद्यम जगत् प्रशासनस्य सहयोगेन सुष्ठु प्रदर्शनं कुर्वत् अस्ति, देशस्य आर्थिक विकासे च योगदानं करोति। केन्द्रीय पथ परिवहन राजमार्ग मन्त्री नितिन गडकरी उक्तवान् यत् आधारभूत संरचना विकास परियोजनाः विशेषतया राजमार्ग निर्माण कार्याणि सकले अपि देशे सजवं विधीयमानानि सन्ति। एतद्द्वारा बृहत्तम स्तरे जनाः लाभान्विताः भवन्ति। श्रीगडकरी तेलंगाना राज्ये राष्ट्रिय राजमार्ग परियोजनायाः उद्घाटनावसरे सम्भाषते स्म। अत्रांतरे तेन राज्ये अन्यासाम् अपि 17 परियोजनानां निर्माणाय आधारशिलां स्थापितवान्। पथ परिवहन मन्त्री उक्तवान् यत् आगामि वर्षद्वये राजमार्गाणां निर्माणे अत्र 3 लक्ष कोटि रूप्यकाणां निवेशः भविष्यति।
संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉ एस जयशंकरः निजयात्रायाः अग्रिमे चरणे बांग्लादेशतः भूटानं प्रति प्रस्थितः। गतदिने ढाका नगरं सम्प्राप्तवान् विदेशमन्त्री जयशंकरः तत्रत्यं प्रधानमन्त्रिणं मिलितवान्। अनन्तरं बांग्लादेशस्य निज समकक्षेण समं अपि वार्तां कृतवान्। वार्तावधौ नेतृद्वयेन पारस्परिक हित विषयाः चर्चिताः, सममेव महत्वपूर्णानि क्षेत्रीय वैश्विक प्रकरणानि चापि चर्चितानि। वार्तायाः अनन्तरं वार्ताहरान् सम्बोधयन् डॉ जयशंकरः कथितवान् यत् यात्रायाः उद्देश्यं द्वयोः देशयोः सम्बन्धेषु अतोपि दृढतापादनम् अस्ति। तत्रैव बांग्लादेशस्य विदेशमन्त्री डॉ एके अब्दुल मोमिन उक्तवान् यत् द्वयोः देशयोः मध्ये मित्रता सहयोग कारणात् लम्बितानां प्रकरणानां समाधानं विहितम्। केन्द्रीय शिक्षा कौशल विकास उद्यमिता मन्त्री धर्मेन्द्र प्रधानः अद्य बेंगलुरुनगरे राष्ट्रिय शिक्षा नीतेः अन्तर्गतं राष्ट्रिय पाठ्यक्रम संरचनायै आवश्यक पत्राणि प्रकाशितवान्। एतानि आवश्यक विवरण पत्राणि राष्ट्रिय शिक्षा नीतेः अथ राष्ट्रिय पाठ्यक्रम संरचनायाः मध्ये अद्भुत प्रयासपराणि कार्याणि विधास्यन्ति। एतद्वारा नव राष्ट्रिय पाठ्यक्रमस्य पाठ्यपुस्तकानां च निर्माणे नवीनता आपादयिष्यते। भारतीय ऋतु विज्ञान विभागेन महदुष्ण प्रकोप कारणात् राजस्थाने महाराष्ट्रस्य विदर्भस्थले च आगामि दिनद्वयं यावत् ऑरेंज वर्णपरा संचेतना प्रसारिता अस्ति। उष्णवायु प्रकोपम् आलक्ष्य राजस्थाने अद्य प्रभृति नव जनपदेषु केसर वर्ण संचेतना अथ कतिपय जनपदेषु पीत वर्ण संचेतना प्रसारिता अस्ति। उष्णता कारणात् राज्ये पेयजलस्य विद्युतः च संकटं वर्धितुं शक्नोति। तत्र राज्ये विद्युत् संकटं ग्रामेषु नगरेषु चापि अनुभूयन्ते जनाः। वार्ताहरानुसारं उष्णप्रकोप कारणात् जनजीवनं तत्र दुष्प्रभावितं जातम्। तत्रैव महाराष्ट्रे आगामि दिनद्वयम् आलक्ष्य ऋतुविभागेन वर्धाक्षेत्रस्य नैकेषु जनपदेषु उष्णप्रकोप संचेतना प्रसारिता अस्ति। विभागानुसारं उष्णप्रकोपेण बालाः वरिष्ठनागरिकाः रोगाक्रान्ताः च जनाः महद्ष्प्रभाविताः भवितुं शक्नोति। महादुष्ण प्रकोपं ध्यात्वा ऋतुविभागेन पंजाब हरियाणा दिल्ली पश्चिमोत्तर प्रदेशे मध्यप्रदेश झारखण्डेषु चापि आगामि दिनत्रयार्थं संचेतना प्रसारिता अस्ति। थलसेना प्रमुखः मनोज मुकुन्द नरवणे उक्तवान् यत् अफगानिस्तानतः कश्मीरे सैन्य उपकरणानि बृहन्मात्रायां प्राप्यमाणानि सन्ति। द्विसहस्रतमे वर्षावधौ पूर्वं यदा अफगानिस्ताने तालिबानातंकः आसीत् तदानीं कश्मीरे अपि अफगान आतंकिनः निगडिताः मारिताः च आसन्। श्री नरवणे प्रतिपादितवान् यत् रायसीना संवादे गतदिने एतत् सम्बद्धं दृश्याङ्कन प्रमाणं प्रकाशितं गतम्। तेन एतदपि सूचितं यत् सैन्यबलेन कश्मीरे तादृशानि शस्त्राणि नाइट विजन समानानि उपकरणानि च प्राप्यन्ते यानि शतप्रतिशतं अफगानिस्तानतः एव प्राप्तानि सन्ति। उत्तरप्रदेशे अद्य रमजान मासस्य अन्तिमा शुक्रवासरीया अल्विदा नमाज प्रार्थना शान्तिरीत्या सम्पन्ना। प्रथमं तावत् अल्विदा जुम्मा प्रार्थना एषा राज्यस्य मार्गेषु नैव सम्पन्ना। एषा प्रार्थना प्रायः द्विवर्षानन्तरं मस्जिदेषु सम्पादितं गता। उत्तरप्रदेश प्रशासनेन निर्दिष्टः आसीत् यत् एषा प्रार्थना सभा केवलं मस्जिदेषु एव आयोजयिष्यते न तु मार्गेषु। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य आभासीय पटल माध्यमेन ऐषमः सेनिकॉन सम्मेलनम् उद्घाटितवान् इति वार्ताः।